ஸ்ரீமன் நாராயணீயம் ஸ்ரீ நாராயண பட்டத்ரி திருவடிகளே சரணம். 72வது தசகம். அக்ரூரர் வருகை. கம்சோதநாரதகிரா விரஜவாசினம் த்வாம் ஆகன்யதீன ஹிருதய சகிகாந்தினேயம் आहूय कार्मुகமகச்சலதோ பவந்த ஆனேதுமேன மகினோ दहिनादसायिन् अक्रूर एष भवदङ्घ्रिपरशिराय त्वद्दर्शनाशममनाशिधि बालभीत्या दस्त्याज्ञयैव पुनरीषिदुमुद्यतस्त्वाम् आनन्दभारमधिभूरितरं बभार सोऽयं व्रतेन सुहृदि भवदो निवासं गच्छन् मनोरथगणांस्त्वयि धार्यमानान् आस्वादयन् मुहुरभायभयेन दैवं सम्प्रार्थयन् पदि न किञ्चिदभिव्यजानात् द्रक्ष्यामि वेदसदगीतगदिम्बुमांसं संरक्षयामि किं स्विदभिनाम परिष्वजेयम् किं वक्ष्यते स खलु मां क्वनुवीषितस्यां तित्तं निनाय स भवन्मयमेव मार्गम् भूय क्रमादभिविशन् भवदङ्घ्रिभूतम् बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवाभन पङ्कजाक्ष पश्यन्नवन्तदभवद्विकृतिस्थलानि बांसूष्ववेष्टदभवः शरणाङ्गिदेषु किं ब्रूमहे बहुजनाहि तथाभिजाता एवं तु भक्तिधरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्रः गीतामृत प्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोग्यमानो कच्छन् भवद्भवनसन्निधिमन्वयासीत् दावद्ददर्श पशुदोगविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयमग्रजवन्तमन्दन् ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तम् शायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ भीतनीलरुचिरां परलोपनीयौ नादिप्रभञ्जधृतभूषणचारुवेषौ मन्दस्मिद्रात्रवदनौ स युवां ददर्श धूरात्रदात् समवृह्य नमन्तमेन मुद्धाप्य भक्तकुलमौलिमधोबकूहन् हर्षान्विदाक्षरकिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोदगृहं निनेत नन्देन सागममिदादरमर्शयित्वा तं यादवं तदुदितां निसमय्य वार्तां गोपेषु भूमदिनिदेशकथां निवेद्य नानागदाभिरिहदेन निसामनैषीः चन्द्रागृहे किमुद चन्द्रबहागृहे नु राधागृहेन भवने किमु मैत्रविन्धे दूर्दो विलम्बद इति प्रमदाभिरुच्चै आसङ्गितो निसिमरुत्पुरनादपायाः। सर्वं कृष्णार्पणं. श्री गुरुवायूरप्पन् திருவடிகளே சரணம்.